नमस्कारः। ई-पाठशालायाम् अस्यां भवतः स्वागतम्। अद्य भवतां समक्षे सिद्धान्तशिरोमणि त्रिप्रश्नाधिकारान्तः इति पत्रे भास्कराचार्यस्य परिचयः इति द्वितीयपाठे पठनं भविष्यति। वस्तुतः भास्कराचार्यः ज्योतिर्जगति भास्कर इव प्रसिद्धाः। भास्कराचार्यस्य परिचयः ज्योतिर्विदां प्रप्रथमेन भवेत् इति प्रयासः। अस्य पाठस्य उद्देश्यरूपेण भवान् भास्कराचार्यविषये सम्यक्तया ज्ञातुं प्रभविष्यति। ज्योतिषशास्त्रस्य इतिहासे रुचिः अनेन पाठेन वर्धिष्यति। प्राचीनकालिकी परंपरा अपि ज्ञाने कुशलतां प्राप्स्यसि। प्राचीना परंपराधारीकृत्य नवीन शोधार्थे आधारस्य उपलब्धिर्भविष्यति। वस्तुतः भास्कराचार्यः वैज्ञानिकः, खगोलविदः, गणितविदश्च इति समेषां विषयाणां ज्ञाने भवान् समर्थो भविष्यति। सर्वप्रथमं भास्कराचार्यस्य परिचये भारतीय ज्योतिषशास्त्रस्य परंपरायां प्रतिभासंपन्न सुविदितेषु प्रमुखाचार्येषु आचार्य भास्करो अद्वितीयो गणितज्ञ आसीत्। यस्मात् क्षुब्ध प्रकृति पुरुषाभ्याम इत्यादिना ज्ञानं भवति यत् ते वैष्णवाः दाक्षिणात्याः द्विजा आसन्। अस्य महापुरुषस्य वैदुष्यं न केवलं स्वदेशे अपितु सर्वेषु देशेषु तथा च सर्वेषु शास्त्रेषु दरीदृश्यते। 1063 तमे शकाब्दे 1114 तमे ख्रीष्टाब्दे महाराष्ट्र प्रान्तस्य सह्यकुलाचलाश्रितपुरे विज्जडविडे नाम्नि ग्रामे सम्प्रति बीजापुर नामतः प्रसिद्धः शाण्डिल्यगोत्रोत्पन्नः पंडित माहेश्वरोपाध्याय गणितज्ञगृहे भारतभूषणस्य साक्षात् भास्करस्यावतारो भवत्। भास्करस्य जनक एव एतेषां गुरुरासीत्। तैः स्वयमेव स्वजन्मकृतिश्च प्रसंगे यथा उक्तं रसगुणपूर्णमही समशक नृपसमये भवन् ममोत्पत्तिः रसगुणवर्षेण मया सिद्धान्तशिरोमणि रचितः। पुनः स्वकुलनिवासस्थान परिचय प्रसंगेऽपि तैः उक्तम् आसीत् सह्यकुलाचलाश्रितपुरे त्रैविध विद्वज्जने नाना सज्जन धाम्नि विज्जडविडे शाण्डिल्य गोत्रो द्विजः। श्रौतस्मार्त विचार सार चतुरो निश्शेष विद्यानिधिः साधूनाम अवधिर्महेश्वर कृति दैवज्ञ चूड़ामणिः। तज्जस्तच्चरणारविंद युगल प्राप्त प्रसाद सुधीर मुग्धोद्बोधकरं विदग्ध गणक प्रीतिप्रदं प्रस्फुटम्। एतद्व्यक्त सदुक्ति युक्ति बहुलं हेलावगम्यं विदां सिद्धांत ग्रथनं कुबुद्धिमथनं चक्रे कविर्भास्करः। प्रसंगेऽस्मिन् भारतीय ज्योतिष नामक ग्रंथे श्रीमान शंकर बालकृष्ण दीक्षितो अलिखत् यत् खानदेशे 40 ग्रामात् शरक्रोश 10 मीलानिमितं नैऋत्य दिशि पाटण नामकस्यैकोज्जाड नामको ग्रामोऽस्ति। तत्र मातुर्जगदम्बायाः मन्दिरे एकः शिलालेखोऽस्ति। तस्मिन् शिलालेखे भास्कराचार्यस्य पौत्रश्चङ्गदेवः यादववंशीय सिंहणनृपस्य ज्योतिषशास्त्रस्य राजपण्डित आसीत्। अस्य सिंहणनृपस्य राज्यं देवगिरौ शकः 1132तः 1159 यावत् कालपर्यन्तम् आसीत्। चांगदेवो भास्कराचार्यस्य तस्य वंशस्य चान्यानां विद्वज्जनानां ग्रन्थानाम् अध्यापनाय पाटणैकस्य मठस्य स्थापनम् अकरोत्। सिंहणस्य माण्डलिक निकुम्भवंशीय सोयिदेवः 1129 तमे शकवत्सरे तस्मै मठाय किञ्चित् सम्पत्तिम् अददात्। तस्य भ्राता हेमाडि अपि किंचित सम्पत्तिमददत्। एतादृशी वार्ता तस्मिन् शिलालेखे विद्यते।
अस्य शिलालेखस्य गवेषकः डॉक्टर भाऊदाजी महोदय आसीत्। अस्मिन् शिलालेखे भास्कराचार्यस्य पूर्वापरपुरुषाणां वृत्तान्तोऽपि अस्ति। अधुना सः मठस्तु नास्ति, परन्तु चिह्नानि सन्ति। यथोक्तं शिलालेखे अधोलिखितं वृत्तान्तम्। श्रीमद्भास्करवंशाय भव्यं भूयात् स भूपतिः निकुम्भे यत्र सम्भूतो रामो यस्मान् वये भवत् तत्रासीन् नृपतिर्जितक्षितिपतिर्ध्यातैकलक्ष्मीपतिर् देव ब्राह्मण वंदने ततमति श्रीकृष्ण राजा ह्वयः। शौर्योदार्य विवेक विक्रम गुणैस्तुल्यो नयेना परः पीत्वा पांडव पुंगवर्जित पदम तद्धर्मराजेति यत् प्राप्तांग प्रभवस्ततमतिः प्राप्त प्रतापोन्नतिर् वीरो वैरि वधू विनीत निशरा यश्रीन्द्रराजा ह्वयः। तस्यासी तनयः सतां सविनयः सामंत सीमंतिनी वैधव्य व्रत सद्गुरुर्गुरुणः सत्पुण्य पण्यापणः चतुरस्तुरगारूढ़ो रेवंत इव गोधनः सौंदर्य दर्पः कंदर्पो यं दृष्ट्वा वंगतांगतः। श्री गोदनाद रत्न सिंधोरुद भूतमूर्तिस्तत पुण्यकीर्तिः जितारि चक्र क्षितिपाल शक्र श्री सोहन देवः स्तुत वासुदेवः। शरणागत वज्र पंजरः परनारीषु सदा सहोदरः व्रत सत्यपथे युधिष्ठिरः सततं वैरिवधू भयज्वरः। सः षोडश शतग्रामदेशं दुर्गपुरान्वितं सोहन देवे दिवंयाते शासित तस्यानुसंभवः। त्यागे सूर्य सुतोपमोर्जुन समः शौर्य निकुंबान्वये विख्यात क्षितिपाल भाल तिलक श्री गोवनस्यात्मजः। श्रीमत् सिंहण देव वैरि करटी कंठीरवो यत्करो नंद्यानंद सुनंदने ततमतिर् हेमाद्रि देवश्चिरम्। शांडिल्य वंशे कवि चक्रवर्ती त्रिविक्रमो भूतनयोस्य जातः। यो भोजराजेन कृताभिधानो विद्यापतिर्भास्कर भट्ट नामा। तस्मात् गोविंद सर्वज्ञो जातो गोविंद सन्निभः प्रभाकर सुरस्तस्मात् प्रभाकर इवापरः। तस्मान् मनोरथो जातस्ततां पूर्ण मनोरथः श्रीमान् महेश्वराचार्यस्ततो जनि कवीश्वरः। तत्सूनुः कविवृन्दः वन्दितपदः सद्वेद विद्यालता कंदः कंसरि पुप्रसादितपदः सर्वज्ञ विद्यासदः। यच्छिष्यैः सह कोऽपि नो विविदितुं दक्षो विवादी क्वचित् श्रीमान् भास्कर कोविदः समभवत् सत्कीर्ति पुण्यान्वितः। लक्ष्मीधराख्यो खिलसूरिमुख्यो वेदार्थवित्तार्किक चक्रवर्ती क्रतुक्रियाकांड विचारसारो विशारदो भास्कर नंदनोऽभूत्। सर्वशास्त्रार्थ दक्षो यमिति मत्वा पुरादतः जैत्रपालेन यो नीतः कृतश्च विबुधाग्रणीः। तस्मात् सुतः सिंहण चक्रवर्ती दैवज्ञवर्यो जनिचंगदेवः श्रीभास्कराचार्य निषद्ध शास्त्र विस्तार हेतोः कुरुते मठञ्यः। भास्कर रचित ग्रंथाः सिद्धांत शिरोमणेः प्रमुखाः तद्वंश्यकृताश्चान्ये व्याख्येया मन्मठे नियतम्। एतेषां शिलालेखस्थश्लोकानुसारं भास्कराचार्यस्य अधोलिखिता वंशावली निष्पन्ना भवति। यथा आदौ त्रिविक्रमः, ततः भास्कर भट्टः, ततः गोविन्दः, ततः प्रभाकरः, ततः मनोरथः, ततः महेश्वरः, ततः भास्करः, ततश्च लक्ष्मीधरः, अन्ते च चंगदेवः। केवलं चंगदेवस्य लेखस्य वर्णनेन भास्कराचार्यस्यायं वंशवृक्षः स्पष्टो भवति। इदानीं भास्करस्य जन्मस्थानविषये किञ्चित् चिन्तनम्। प्राचीनकाले पंडिताः प्रायो नृपाणां संसदि गौरवास्पदं स्थानं प्राप्य नृपस्य राज्यस्य वा प्रतिष्ठां स्वप्रतिभाया विकासं कुर्वन्ति स्म। परन्तु भास्करः कस्यापि नृपस्याश्रितः सभापण्डित आसीन्न वा इत्योल्लेखो कुत्रापि न दृश्यते। तेषां वसतिस्थानं सह्यपर्वतं समया विज्जडविड् साम्प्रतं बीजापुर नाम्ना परिज्ञायते। केचन विद्वांसः कथयन्ति यत् जडविड् इत्येव भास्कर ग्रामाभिधानं भणन्ति,
यतो हि वित् जडविड् इत्ययं पदच्छेदं कुर्पन् वित् शब्दो महेश्वरस्य विशेषणरूपो अस्ति इति स्वीकुर्वन्ति। अन्यैः आदेः द्वयोः शब्दयोः लोपात् वीड इति ग्रामनामासीत् इति मन्यन्ते, परन्तु अस्य खण्डनं शङ्करबालकृष्णदीक्षितैर्विहितम्। तैरुक्तं यत् सम्प्रति वीडनामकं स्थानम् अहमदनगरात् 40 क्रोशमितं दूरं प्राचि मोगलै नामकस्थानेऽपि, परन्तु इदं सह्याद्रिपर्वतं निकषा नास्ति, तथा च तत्र भास्कराचार्यस्य कोऽपि वंशजो नास्ति। यवनशासकः अकबरः 1587 ख्रीष्टाब्दे भास्करीयलीलावत्याः पारसी भाषायाम् अनुवादं कारितवान्। तत्रोल्लिखितं यत् भास्कराचार्यस्य जन्मभूमिः याम्यदिशि वेदर नामकस्थानं वर्तते। वेदरः सोलापुरतः 50 क्रोशमितं दूरं पूर्वदिशि भोगलोई नामके स्थाने वर्तते, परन्तु इयमपि सह्याद्रिं समया नास्ति। भास्कराचार्यस्य समये वेदर नामकस्थानात् 15 क्रोशमितं पश्चिमदिशि कल्याण नामक प्रसिद्धनगरस्य शासक चालुक्यवंशीयो नृप आसीत्, परन्तु तत्रापि भास्कराचार्यस्य किमपि वर्णनं नोपलभ्यते। अतः स्पष्टमस्ति यत् वेदरः भास्करस्य वसति स्थानं नासीत्। उपर्युक्त वर्णनेन इदं भवान् जानातु यत् चङ्गदेवस्य शिलालेखस्य सर्वशास्त्रार्थदक्षोऽयं तथा च तस्मात् सुतः सिंहणचक्रवर्ती अनयोः द्वयोः श्लोक्योः उल्लिखितमस्ति यत् राजा जैत्रपालेन भास्करपुत्र लक्ष्मीधरं पाटणपुरतः स्वपुरे आमन्त्रितः। पाटणपुरं यादववंशीय नृपाणां राजधानी देवगिरिं दौलताबाद समया एवासीत्, तथा च सह्याद्रि पर्वतस्य श्रृंखलया सह संलग्नमस्ति, अर्थात् भास्करानुसारं सः सह्याचलाश्रितोऽस्ति। अत्र बहाल नामक ग्रामोऽप्यस्ति, यस्मिन् ग्रामे भास्करवंशीयो अनन्तदेवेन विनिर्मितः देव्याः जगदम्बायाः मन्दिरोऽस्ति। अयं पाटणस्यासन्नेव 20 मीलान्तर्गतमस्ति। अतः स्पष्टमस्ति यत् भास्करस्य मूलनिवासस्थानं पाटण अथवा अस्य समीपे विज्जडविड नाम्नि ग्रामे आसीत्, परन्तु सम्प्रति विख्यातं नास्ति। सर्वेषां मतानां संकेतोऽत्र एव आंशिकरूपेण पूर्णरूपेण वा संघटते। इदानीं भास्कराचार्यस्य कृतीनां विषये चिन्तनं कुर्मः। भास्कराचार्यः स्वयमेव आचार्येण तेन लिखितमस्ति यत् रसगुणवर्षेण मया सिद्धान्तशिरोमणि रचिता। अनेन सिद्ध्यति यत् अस्य ग्रन्थस्य रचनाकालः 1072 शकाब्दः अस्ति। अस्मादपि पूर्वं तैः शिष्यधीवृद्धिद नामक लल्लकृतग्रन्थस्य टीका कृता इति वासनावार्तिक भाष्यावलोकनेन स्पष्टं प्रतीयते। एतत्पश्चादेव आचार्यः चतुर्भागात्मकं सिद्धान्तशिरोमणि नामकं सिद्धान्तग्रन्थमरचयत्। अत्र प्रथमं कस्य भागस्य रचना कृता इत्यत्र भास्कराचार्यस्य ग्रन्थस्य दर्शनेन स्पष्टं भवति यत् कुत्रचित् प्रसङ्गेऽस्मिन् विवादोऽस्ति, परन्तु जनश्रुतिः स्वीकरोति यत् पाटीव्यक्तगणितं लीलावत्याख्यो प्रथमो भागः, अव्यक्ताख्यं बीजगणितं द्वितीयो भागः, ग्रहगणितं तृतीयो भागः, गोलाध्यात्मकः चतुर्थो भाग इति। परन्तु अस्मिन् विषये वासनावार्तिककारः नरसिंहः लिखति यत् अनेन आचार्येण तु पूर्वं ग्रहगणितं रचितं, ततः पाताध्यायानन्तरं पाटी कुट्टक वर्ग प्रकृति बीजसूत्राणि संक्षेपेण विरचितानि। ततो गोलाध्यायस्य ईषदीषदिह मध्यगादौ इत्यन्तं विरचितः। ततो यन्त्राध्यायः,
तदनन्तरमयं प्रश्नाध्यायो रचित इति प्रश्नोत्तराणि पाठ्यादिभिः कथितानि इत्युक्तम्। एवं लीलावती बीजगणितं विरचय्य गोलाध्यायस्य भाष्यं कृतम्। तदनन्तरं ग्रहगणितभाष्यं विनिर्मित्य आचार्यग्रन्थादेवोपलभ्यते। यथा व्याख्याता प्रथमं तेन गोले या विषयोक्तया अहर्गणयोर्भेदो गोले कथितः तत्कारणं गोले कथितम्। गोले सम्यगभिहिता अस्योपपत्तिर्गोले कथितैव। तात्कालिकी करणता गोले कथिता इत्यादिभिः वाक्येन स्पष्टं भवति यत् ग्रहगणितभाष्यं पूर्वमेव गोलाध्यायस्य भाष्यं विरचितम्। साम्प्रतम् एकोऽन्यः करणकुतूहलाख्यः करणग्रन्थोऽपि उपलभ्यते। अस्य ग्रन्थस्य रचना तैः 1905 शकाब्दे कृता। अस्य रचनासमये तेषामायुः 69 वर्षात्मिकासीदिति स्पष्टं, परन्तु भास्कररचितं बीजोपनयं नामकं पुस्तकं मुद्रितमुपलभ्यते। ग्रहेषु अन्तर निवारणार्थम् आचार्येण अस्मिन् ग्रन्थे बीजकल्पना कृता इति तेषां वाक्येनैव स्पष्टं प्रतीयते। यथा इदानीं ग्रहाणां बीजकर्म आह अनेन प्रतीयते यदाचार्यस्य बीजसंस्करणम् अभीष्टमासीदिति। वर्णितान् ग्रन्थान् विहायोऽपि तेषाम् अन्ये ग्रन्थाः अपि सन्ति, परन्तु सम्प्रति ते न उपलभ्यन्ते। तैः यन्त्राध्याये नाडीबलयन्त्रप्रतिपादने सर्वतोभद्रयन्त्राख्यस्य ग्रन्थस्य परिचयो दत्तः। यथोक्तं स चाङ्कनप्रकारः सर्वतोभद्रयन्त्रे मया पठितः इत्यादिना, परन्तुयं ग्रन्थो अद्यावधि कैरपि न दृष्टः। एवमेव तेषां भास्करव्यवहारविवाहपटलाख्यो उद्वाहमुहूर्तग्रन्थरुल्लेखोऽपि बहुषु ग्रन्थेषु उपलभ्यते। यथा माधवैः रत्नमालाटीकाकारैः 1-1-8-5 शकाब्दो भास्करव्यवहारः इत्याख्यस्य ग्रन्थस्य उल्लेखः कृतः। रामाचार्यकृतविवाहपटलटीकायां भास्कराचार्यस्य एको विवाहविषयकः श्लोकोऽपि मिलति। भास्कराचार्यकृतस्य विवाहपटलस्योल्लेखः शार्ङ्गीयविवाहपटलग्रन्थे मिलति। अत्र लिखितं वर्तते यत् उपर्युक्त यदस्माभिः उक्तमस्ति अनेन भास्करस्य एते उपलब्धग्रन्थाः। तच्च सिद्धान्तशिरोमणिः, अस्य विभागाः पाटीगणितं, लीलावती, बीजगणितं, ग्रहगणितं, तदेव ग्रहगणिताध्यायः इति कथ्यते, गोलाध्यायश्च। पुनश्च करणकुतूहलम्, अग्रे च बीजोपनयं, सर्वतोभद्रयन्त्रं, भास्करव्यवहारः, विवाहपटलः, शिष्यधीवृद्धिदतन्त्रस्य टीका इति भास्करस्य प्रसिद्धाः ग्रन्थाः मिलन्ति। यथा माधवैः रत्नमाला टीकाकारैः 1-1-8-5 शकाब्दे भास्करव्यवहारः इत्याख्यस्य ग्रन्थस्य उल्लेखः कृतः। रामाचार्यकृतविवाहपटलटीकायां भास्कराचार्यस्य एकः विवाहविषयकः श्लोकोऽपि मिलति। भास्कराचार्यस्य ग्रन्थानाम् उपलब्धिः वस्तुतः सर्वतो प्रसिद्धा विद्यते। पुनश्च तत्रैव अन्येषामपि बहूनां ग्रन्थानां प्रसिद्धिर्प्राप्यते। तत्र च विवाहविषयकः अन्यः विवाहपटलस्य उल्लेखे शार्ङ्गीयविवाहपटलग्रन्थे तस्य उल्लेखः प्राप्यते। अत्रापि भास्कराचार्यस्य ये विशेषग्रन्थाः सन्ति, येषां कारणात् भास्कराचार्यस्य विशेषप्रसिद्धिर्विद्यते, तेषु तस्य प्रप्रथमः सर्वतो प्रसिद्धः ग्रन्थः सिद्धान्तशिरोमणिः। तस्य प्रसिद्धिः कथं विद्यते इति सिद्धान्तशिरोमण्याः आदावेव भास्कराचार्येण सिद्धान्तस्य अध्ययनप्रयोजनं वर्णितं। सः सिद्धान्तस्य लक्षणं वर्णयति, तथा च सिद्धान्तस्य वर्णनप्रयोजनमपि तत्रैव वर्णयन् कथयति। त्रुट्यादिप्रलयान्तकालकलना मानप्रभेदक्रमात् चारश्च द्युसदां द्विधा च गणितं प्रश्नास्तथा सूत्तराः
भूधिष्ण्यग्रह संस्थितेश्च कथनं यंत्रादि यत्रोच्यते सिद्धान्तः स उदाहृतोऽत्र गणितः स्कन्ध प्रबंधो बुधैः। भास्कराचार्यस्य इदमेव वैशिष्ट्यं विद्यते यत् सः सिद्धान्तस्य प्रतिपक्षी विद्यते, पक्षपाती च विद्यते। सिद्धान्ताध्ययन प्रयोजने त्रुटिकालात् आरभ्य प्रलयकालपर्यन्तं कालस्य गणना क्रियते। तत्र च ग्रहाणां संस्थितेः तेषाम् अवस्थितेः अध्ययनं सिद्धान्ते क्रियते इति भास्कराचार्यः लिलेख। तत्रैव यन्त्राणां स्थितिः, यन्त्राणां निर्माण प्रक्रिया, यन्त्राणां प्रयोजनं च गणिताध्ययने ग्रह साधने केन प्रकारेण कर्तव्यम् इत्यपि भास्कराचार्यः सिद्धान्तपक्षे एव लिखति। तत्र च सिद्धान्तशिरोमणिः मुख्यतया भागचतुष्टये विभक्ता, यथा पूर्वमपि अस्माभिः परिचये कथितं। तस्य प्रथमः भागः पाटीगणितं, द्वितीयः भागः लीलावती, तृतीयः भागः बीजगणितं, चतुर्थे च ग्रहगणितं, ग्रहगणिताध्यायः। पाटीगणितम् इत्यत्र लीलावत्याः विशेषप्रसिद्धिर्विद्यते। तत्र भास्कराचार्यः लीलावत्याः लेखनसमये पाटीं सद्गणितस्य वच्मि चतुर प्रीतिप्रदां प्रस्फुटाम् इति लिखति। कारणं बालकान् ये गणितप्रवेशबुद्धयः सन्ति तान् गणितस्य विशेषशिक्षां प्रयच्छन् सः स्वकीयां पुत्रीं लीलावतीम् अभिलक्ष्य लीलावतीं रचयामास। आदौ एव भगवतः गणेशस्य अत्यन्तं रोचकी वन्दना तेन कृता। लीला गल लुलल्लोल कालव्याल विलासिने गणेशाय नमो नील कमलामल कान्तये। ततः आरभ्य सः गणितप्रवेशे बालकान् प्रेरयति। ये च गणितसूरयः सन्ति, गणिते कृतपरिश्रमाः सन्ति, तान् अपि प्रेरयति। आदौ एव सः गणितस्य संकलितव्यविकलितयोः श्लोकार्धेन वर्णनं करोति। कार्यः क्रमादुत्क्रमथोतवाङ्क योगो यथास्थानकम् अन्तरं वा। अनेन सह अंकानां लेखनपद्धतिः या विद्यते, अंकानां वामतो गतिः इत्यनेन यथास्थानकान् अंकान् विलिख्य क्रमेण तेषां योगः अनन्तरम् उत्क्रमेण च तेषां योगः केन प्रकारेण कर्तव्यः इति भास्करो लीलावत्यां लिखितवान्। ततश्चाग्रे तेषां वियोगोऽपि तया एव रीत्या क्रमेण अनन्तरम् उत्क्रमेण च कथं कर्तव्यम् इत्यपि भास्करः लिखति। अग्रे च योगवियोगानन्तरं तेषां गुणनपद्धतिः प्रकारचतुष्टयेन प्रकारपञ्चकेन वर्णयामास इत्येव तस्य लीलावत्याः विशेषं कौतुकम्। अतः भास्कराचार्यस्य लीलावती गणित विद्या प्रविवक्षूणां मध्ये विशेषरूपेण विशेषं स्थानमावहति। पुनश्च येषां मतिः लीलावती अध्ययने प्रबुद्धा जाता तेषां समक्षे सः बीजगणितम् इति गणितं रचयामास। बीजगणिते अंकानां स्थाने अक्षराणां योजनेन, अक्षराणां व्यवस्थापनेन गणितस्य बोधः कथं भवेत् तत्र अव्यक्तगणितम् इत्यपि बीजगणितस्य द्वितीयं नाम। संख्याः तत्र अव्यक्ताः, तेषाम् अव्यक्तसंख्यानां माध्यमेन व्यक्तपरिणामं कथं प्राप्येरन् इति विषये भास्कराचार्यः सम्यक्तया उल्लेखं कृतवान्। पुनश्च तस्य अग्रिमः भागः ग्रहगणितं, ग्रहगणिताध्यायः इत्यत्र सः ग्रहाणां स्थितिं विज्ञाय तेषां सिद्धीकरणं, तस्य ग्रहस्य गतेः स्पष्टीकरणं कृतवान्। तत्रैव ग्रहस्पष्टीकरणस्य विषये भास्कराचार्यः तस्य उद्देश्यान् लिखति। यात्रा विवाहोत्सवजातकादौ खेटैस्फुटैरेव ग्रहस्फुटत्वम्। यात्राकाले, विवाहकाले, उत्सवे, जातकादिनिर्णये च यावत्पर्यन्तं ग्रहाणां सिद्धता स्पष्टीकरणं न भवति तावत्पर्यन्तं फलस्यापि स्पष्टीकरणं न भवति।
अतएव ग्रहगणिताध्याये विशेषरूपेण प्रयत्नेन च सः ग्रहस्पष्टीकरणगणितं वर्णयामास। भास्कराचार्यस्य ग्रहस्पष्टीकरणवैशिष्ट्यम् इदमपि विद्यते। तत्रैव सः विशेषान् काञ्चन संस्कारान् अपि उक्तवान्। तत्र तस्य उदयान्तरसंस्कारः विशेषरूपेण प्रसिद्धः। तत्रैव च बीजसंस्कारमप्याह भास्कराचार्यः। विशेषरूपेण गोलाध्यायेऽपि तस्य विशेषा मतिः। गोलाध्यायस्य वर्णनस्य प्रयोजनं पृथक्तः किमर्थमित्यत्र भास्कराचार्यस्य स्पष्टता विद्यते। गोलाध्यायो नाम सम्पूर्णस्य ब्रह्माण्डगोलस्य का स्थितिः, भुवः का स्थितिः, चन्द्रस्य कीदृशी स्थितिः, सूर्यस्य च कीदृशी स्थितिः इत्येतेषां समेषां ग्रहाणां स्थित्याः स्पष्टीकरणं गोलाध्यायेन सम्भवम्। अतएव पृथक्तः गोलाध्यायं व्याख्यानं कृतवान्। गोलाध्यायस्य गोलाध्यायः सर्वेषामपि ग्रहाणां कक्षाणां व्याख्यानं करोति। तत्र सः लिखति भूमेः शशाङ्कज्ञ कविरवि कुजेज्यार्कि नक्षत्र कक्षा इत्यनया रीत्या क्रमेण ग्रहाणां कक्षानुक्त्वा वारक्रमादिकं प्रतिपादितवान् भास्कराचार्यः। विशेषरूपेण सिद्धान्तशिरोमणेः सांकेतिकं सामूहिकं च यदि दर्शनं निदर्शनं भवति चेत् तत्र खगोलशास्त्रमेव तस्य प्रतिपाद्यं विद्यते। अतः सिद्धान्तशिरोमणिः प्राचीनं खगोलशास्त्रीयम् इति ग्रन्थः विद्यते। अग्रे च तस्य अग्रिमे ये ग्रन्थाः सन्ति तेषां विषये इदानीं किञ्चित् वच्मि। भास्कराचार्यः न केवलं सिद्धान्तविषये एव कृतभूरिपरिश्रमः अपितु अन्येषां विषयाणां रचनां कृत्वा अन्येषां ग्रन्थानां रचनां कृत्वा सः स्वस्य ज्ञानम् अपि प्रदर्शयति। सिद्धान्तशिरोमणेः रचनां कृत्वा सः आत्मानं खगोलवित् वर्णयति। तत्रैव सः अस्याः भुवः आकर्षणशक्तेः प्रतिपादनमपि कृतवान्। आकृष्टिशक्तिश्च महीतया यत् खस्थं गुरुं स्वाभिमुखं स्वशक्त्या आकृष्यते तत् पततीव भाति समे समन्तात् क्वपतत्वियं खे इत्यत्र भास्कराचार्यः भुवः आकर्षणशक्तिः काचिदस्ति इति प्रतिपादितवान्। वस्तुतः बौद्धानां जैनानां मतानामपि सः समीक्षणे उक्तवान् भूखेदः खलु याति इति बुद्धिर्बौद्धमुदा कथम् इति बौद्धानां मतं। द्वौ द्वौ रवीन्दु भगणौ च तद्वत् एकान्तरौ ता उदयं व्रजेतां यदब्रुवन्नेव मनम्बराद्या ब्रवीम्यतस्तान् प्रतियुक्ति उक्तम् इति जैनानां मतं। द्वयोः अपि मतयोः वैविध्यं विद्यते। बौद्धाः कथयन्ति यत् भुवः निरन्तरम् अधः गच्छति। तेषां मतस्य खण्डनं कृतवान् सः। यदि एवं भवति तर्हि भुवः उपरि कश्चन पदार्थः क्षिप्यते तर्हि सः पुनः भुवं नागच्छेत् इत्यनेन प्रमाणेन बौद्धानां मतस्य निराकरणं भवति। पुनश्च द्वौ द्वौ रवीन्दु इति उक्ते सति जैनानां या बुद्धिर्विद्यते तस्य खण्डनं चकार। अतः एक एव सूर्यः एक एव चन्द्रः 24 होरात्मके काले 6 घट्यात्मके काले स एव सूर्यः स एव चन्द्रः पुनः उदयक्षितिजं प्राप्नोति उदयञ्च प्राप्नोति इति सिद्धान्तं प्रतिपादितवान् सिद्धान्तशिरोमणौ। अतएव तस्य सिद्धान्तशिरोमणि ग्रन्थः वन्दनीयः। अग्रे च करणग्रन्थेऽपि सरलरीत्या सः करणग्रन्थं प्रतिपादितवान्। तस्य नाम करणकुतूहलम्। करणकुतूहले विशेषरूपेण वर्षसाधनार्थं पञ्चाङ्गसाधनार्थं सः ग्रन्थस्य रचनां कृतवान्। अतः करणगणितं विशेषरूपेण सः तत्र प्रतिपादयति। अनेन स्वस्य करणगणितज्ञानमपि सः प्रदर्शयति। पुनश्च तस्य अन्येऽपि ग्रन्थाः बीजोपनयं, सर्वतो भद्रयन्त्रं, भास्करव्यवहारः, विवाहपटलः, शिष्यधीवृद्धितन्त्रस्य टीका। अत्र सारांशरूपेण यदि वदामि तर्हि विवाहपटलम् इत्यत्र विवाहविषयकविषयान् सः वर्णयामास। शिष्यधीवृद्धितन्त्रस्य टीकां कृत्वा
तदानीन्तनकालस्य लल्लस्य ग्रन्थस्य अपि वैविध्यं प्रतिपादयामास। इदमित्थं रूपेण भास्कराचार्यस्य सकलमपि शास्त्रजातं यज्ञानं विद्यते तदस्माकं कृते अतीवोपयोगी विद्यते। छात्राणां कृते भवतां कृते च ये खलु प्राचीन खगोलशास्त्रस्य अध्ययने इच्छुकाः सन्ति तेषां कृते च भास्कराचार्यस्य अध्ययनं तेषां ग्रन्थानाम् अध्ययनम् उपयोगी विद्यते। इदानीम् अस्य पाठस्य अध्ययनेन भवान् किं ज्ञातवान् तस्य सारांशरूपेण वदामि। 1036 तमे शकाब्दे 1114 तमे ख्रीष्टाब्दे महाराष्ट्र प्रान्तस्य सह्यकुलाचलाश्रितपुरे विज्जडविडे नाम्नि ग्रामे सम्प्रति बीजापुर नामतः प्रसिद्धः शाण्डिल्यगोत्रोत्पन्नः पंडित माहेश्वरोपाध्याय गणितगृहे भारतभूषणस्य साक्षात् भास्करस्य अवतारो अभवत् इति भास्कराचार्यस्य जन्म विषये भवता ज्ञातम्। स्वप्रमुखकृतेः प्रसंगे स्वयमेव आचार्येण उल्लिखितमस्ति यत् रसगुणवर्षेण मया सिद्धान्तशिरोमणि रचितः। अनेन सिद्ध्यति यत् अस्य ग्रन्थस्य रचनाकालः 1072 शकः अस्ति। अनेन भवान् सिद्धान्तशिरोमणेः रचनाकालविषये ज्ञातवान्। अस्मादपि पूर्वं तैः शिष्यधीवृद्धिद नामक लल्लकृतग्रन्थस्य टीका कृता इति वासनावार्तिक भाष्यावलोकनेन स्पष्टं प्रतीयते। एतत्पश्चादेव आचार्यश्चतुर्भागात्मकं सिद्धान्तशिरोमणि नामकं सिद्धान्तग्रन्थम् अरचयत्। अत्र प्रथमं कस्य भागस्य रचना कृता इति प्रसंगे विवादः, परन्तु जनश्रुतिः स्वीकरोति यत् पाटीव्यक्तगणितं लीलावत्याख्यो प्रथमो भागः, अव्यक्ताख्यं बीजगणितं द्वितीयो भागः, ग्रहगणितं तृतीयः, गोलाध्यायश्च चतुर्थो भागः इति भवान् ज्ञातवान्। साम्प्रतम् एकः अन्यः करणकुतूहलाख्यः करणग्रन्थोऽप्युपलभ्यते। अस्य रचनाकालः 1905 शकाब्दः इति एतेषु विषयेषु भवान् सम्यक्तया पठितवान् ज्ञातवान् इति शुभकामनाः।